मङ्गलाचरणं कुर्मः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् अस्माभिः हलसन्धिप्रकरणे विद्यमानाः ये आदेशाः भवन्ति ते सर्वे अपि पठिताः। आदेशेषु तत्र जष्ट्व, चर्त्वं, श्चुत्वं, ष्टुत्वं तेषाम् अपवादात्मकसूत्राणि, अनुनासिकः आदेशः, परसवर्णः, पूर्वसवर्णः, लोपादेशः, छत्वम्, अनुस्वारः तथा मकारसम्बन्धिनी अनुस्वारस्य अपवादात्मकसूत्राणि अपि अस्माभिः पठितानि। ततः आरभ्यते नूतनं प्रकरणम् आगमप्रकरणम्। आगमप्रकरणे अस्माभिः किं किं पठिष्यते तेषां विषये किञ्चित् अधुना अद्य परिचयं दास्यामि। कुत्र आगमः कर्तव्यः तेषां विषये किञ्चित् बोधयिष्यामि। तदनन्तरं वयं पुनः हल्सन्धिः सिंहावलोकनं कुर्मः। एकवारं स्लैड् शेर् करोमि। एतत् अभूत्। अधुना सूत्रेषु यावत् वयं हल्सन्धेः अन्तिमः भागं तथा विसर्गसन्धेः अध्ययनं वयं करिष्यामः, तत्र सर्वत्रापि एतेषां सूत्राणाम् उपयोगः भविष्यति अष्टाध्यायी सूत्रक्रमेण। भवन्तः अस्य स्क्रीन्शाट् स्वीकृत्य स्थापयन्तु। यथा यथा समयं लप्स्यते तथा भवन्तः एतेषां पारायणं प्रतिदिनं कुर्वन्तु। कक्षा भवेत् उत न भवेत्, भवन्तः पारायणं कुर्वाणाः भवन्तु। पश्यन्तु। ततः आगमविषये किञ्चित् ज्ञास्यामः। वस्तुतः आगमः यः आगमः भविष्यति सः त्रिविधः एव। तत्र टित् आगमः वर्तते, कित् आगमः वर्तते, मित् आगमः। टित्, कित्, मित्। अधुना एतेषां विषये किञ्चित् अवगन्तव्यं। कथं? टित् इति शब्देन किं मनसि आयाति, कित् इति संज्ञया किं मनसि आयाति, अथवा मित् इति कथनेन किं ज्ञायते। इत् इति शब्दः श्रुतः खलु। इत् इति काचन संज्ञा अस्ति खलु। यस्य टकारः इत् संज्ञकः अस्ति सः टित्, यस्य ककारः इत् संज्ञकः सः कित्, यस्य मकारः इत् संज्ञकः सः मित्। अधुना अत्र ज्ञायते इत् संज्ञा किमर्थं कृता आसीत् पाणिनिना। तया इत् संज्ञया हलन्त्यम् इति सूत्रेण इत् संज्ञा क्रियते। इतोपि बहवः सूत्राः सन्ति, इतोपि 5 सूत्राणि सन्ति यैः सूत्रैः इत् संज्ञा क्रियते। उदाहरणार्थम् अपरम् इत् संज्ञा विधायकं सूत्रम् अस्माभिः पठितम् उपदेशे जनुनासिक इत्। नाम स्वराणामपि इत् संज्ञा भवति, व्यञ्जनानाम् अन्तिमव्यञ्जनानां संज्ञा भवति हलन्त्यम् इत्यनेन इत् संज्ञा भवति, स्वराणामपि इत् संज्ञा भवति उपदेशे अच् अनुनासिक इत्। अस्तु, इतोपि कानिचन सूत्राणि सन्ति, यथा समयं वयं पठिष्यामः, यथा स्थानं पठामः। अस्तु, अयं प्रकारः ज्ञातव्यः। अधुना टकारस्य इत् संज्ञा अस्ति चेत् टित् आगमः, ककारस्य इत् संज्ञा अस्ति चेत् कित् आगमः, मकारस्य इत् संज्ञा अस्ति चेत् मित् आगमः। उदाहरणानि किम्? अग्रे अग्रे यथा प्रकरणं यथा स्थानं वयं पठिष्यामः। ईट्, नूट्, धूट्, गमुट् इत्यादयः आगमाः सन्ति। तेषाम् आगमानाम् अन्ते टकारः अस्ति, तस्य टकारस्य इत् संज्ञा। नुट् इति अपि आगमः, आगमस्य अन्ते नाम आदेशाः, आगमाः, प्रत्ययाः, धातवः एते सर्वेपि उपदेशाः कथ्यन्ते।
अधुना यद्यपि अयम् आगमः उपदेशे गण्यते इति कृत्वा उपदेशस्य अन्ते यदि हलन्तवर्णः भवति तत्र हलन्त्यम् इति सूत्रेण तस्य अन्ते विद्यमानयः व्यञ्जनं यद्व्यञ्जनं तस्य इत्संज्ञा भवति। इत्संज्ञायाः फलं किं भवन्तः जानन्ति एव, तस्य लोपः भविष्यति, इकारः एव अवशिष्यते। अस्तु, किन्तु तत्र यदि लोपः एव करणीयः आसीत् चेत् तस्य इत्संज्ञा किमर्थं कृता इति प्रश्नः उद्भवति। प्रश्नश्चेत् अधुना अस्मिन् अध्याये आगमप्रकरणे एवं ज्ञास्यते किमर्थं तस्य इत्संज्ञा कृता। यदि टकारः स्थापितः चेत् तकारे एव किमर्थं स्थापितः, यदि कुत्रचित् कुक् इति स्थाप्यते तत्र ककार एव किमर्थं स्थाप्यते, अथवा मित् इत्यत्र मकारः एव किमर्थं क्रियते, तस्य अस्ति प्रयोजनम्। अधुना पश्यन्तु, टकारः इत् संज्ञकः यस्य सः टित्, ककारस्य इत् संज्ञा अस्ति चेत् सः कित्, मकारस्य इत् संज्ञा अस्ति चेत् मित् इति सरलम्। आदेशाः आगमाः इमे भविष्यन्ति, इतोपि अधिकाः सन्ति, किन्तु उदाहरणार्थं मया किञ्चिदेव स्थापितम्। अस्मिन् प्रकरणे गमुट् धुट् इति आगमाः अस्माभिः पठिष्यन्ते। कुक् सम्बन्धी अपि कुक् टुक् इति एकः आदेशः भविष्यति, तस्मिन् विषये अस्मिन् प्रकरणे पठिष्यते। अग्रे अग्रे अपि तस्य विचारः भविष्यति एव। नुमागमः मुमागमः अम् आगमः नुम् इत्यादिकं हरिणाम् इति रूपं साध्यते, तत्र नुमागमः क्रियते। यत्र यत्र सुबन्तप्रक्रियायां तस्य उपयोगः सम्यक्तया अस्माभिः पठिष्यते। अस्तु, अधुना प्रश्नः कः प्रश्नः, आगमः यस्य कृते विहितः तस्य पूर्वम् अथवा तस्मात् पूर्वं भवति उत तस्मात् परं भवति, नाम अन्ते भवति अथवा मध्ये भवति इति। यदि इट् आगमः मित्रवद् भवति इति कन्सेप्ट, इट इज लाइक अ फ्रेंड। सो फ्रेंड इज गोइंग टू गिव अस प्लेस टू सिट हिम, बट वेयर इट इज गोइंग टू गिव, बिफोर, आफ्टर और इन बिटवीन, that is the question. Now it depends upon a particular agama. If there is a tit agama, then there is some paribhasha sutra we have to focus on. There are only two paribhasha sutra which are going to tell about the place of agama, where we should do. For example, let's see first sutra, adyantau takitau. This is next sutra in our topic, adyantau takitau. I am going to explain very elaborately in this sutra after some slides, but let's understand adi antau. Adi antau, adi plus anta, these are two words. Adi means you know, and anta also you know. Anta means the end. Okay, so if we make a dual, it would be adyantau. Like antah shabda, antah antau, ramah ramau, adyantau. Takitau नाम किम, इत शब्दं यदि चालयामः इतौ इतौ इति द्विवचनं खलु। कीदृशौ इतौ, टक, यदि टित् अस्ति चेत् टकितौ, टित् प्लस कित् उभयोः मिलित्वा टकितौ इति रूपं जायते। यदि आगमः टित् अस्ति चेत् सः आदि भवति, यदि आगमः कित् अस्ति चेत् सः अन्ते भवति इति अर्थः। सरलः खलु। यदि कुत्रापि आगमः विधीयते, यथा धुट् आगमः, गमुट् आगमः, तस्य अन्त्यवर्णः यदि टित् अस्ति चेत् सः आदेशः यस्य कृते विहितः स तस्य आदि भवति, आदौ भवति इति अर्थः। एतावता स्पष्टम्। उदाहरणेन इतोपि स्पष्टी भविष्यति। अस्तु, यदि आगमः कित् आगमः अस्ति, उदाहरणार्थं कुत्रचित् यदि कुक् इति आगमः विधीयते, तत्र अयं द्रष्टव्यम्, अयं वर्णः टकारः अस्ति उत ककारः अस्ति उक मकारः अस्ति। यदि कित् अस्ति चेत् अनेन सूत्रेण आद्यन्तौ टकितौ, अनेन सूत्रेण किं भवति, यदि कित् अस्ति चेत् सः अन्ते भवति। यदि टित् अस्ति चेत् आदि भवति,
कित् अस्ति चेत् अन्ते भवति। वाट् अबौट् मित् आगमः, तस्य विषये एकं सूत्रं बहु अग्रे वर्तते, किन्तु अधुना प्रकरणम् अस्ति, प्रकृतम् अस्ति इति कृत्वा तस्यापि विचारः अधुना वक्ष्यामि। यथास्थानं वयं पश्यामः तस्य उपयोगः। पश्यन्तु, नुम् इति कश्चन आगमः। अधुना नुम् अयं मित् वर्तते, अयं टित् अपि न कित् अपि न इति चेत् तत्र आदौ अपि न कर्तुं शक्यते, अन्ते अपि न कर्तुं शक्यते यस्य कृते विहितः चेत् का व्यवस्था उच्यते? मित् अचः अन्त्यात् परः, मिदचोऽन्त्यात् परः इति सूत्रं। नाम यदा यदा मित् आगमः भवति, यस्य मकारस्य इत् संज्ञा अस्ति, तादृक् यदि आगमः अस्ति चेत् सः अचः अन्त्यात्, अचः नाम स्वरः, यदि तत्र यस्य कृते विहितः तस्मिन् पदे कति स्वराः सन्ति तद् द्रष्टव्यं। यदि अन्त्यस्वरः यः वर्तते, अन्त्यात् परः सः मिदागमः कर्तव्यः। अनेन स्पष्टं स्यात्। अधुना प्रत्येकं विषये किञ्चित् अत्र स्थापयामि। यदि टित् आगमः अस्ति चेत् यस्य कृते विहितः तस्य आदौ भवति। यदि कित् आगमः अस्ति चेत् सः यस्य कृते विहितः तस्य अन्ते भवति। यदि मित् आगमः अस्ति चेत् सः अन्त्यात् अचः परः। अधुना एतत् स्लैड् वर्तते, तत् सेपरेट् भवन्तः स्क्रीन्शाट् कृत्वा स्थापयन्तु। प्रतिदिनम् अस्य उपयोगः भविष्यति अधुना यावत् एतत् प्रकरणं समाप्तिं यास्यति। अस्तु, अग्रे सरामि। प्रथमं सूत्रम् अस्य अस्ति आद्यन्तौ टकितौ। पुनः तदेव विचारः अस्ति। टित् कितौ यस्य उक्तौ तस्य क्रमात् आद्यन्तौ अथवा आद्यन्त अवयवौ स्तः इति। अर्थः सरलः। एकवारं पुनः किञ्चित् समासादिकम् उद्घाट्य अहं दर्शयामि। आदिः च अन्तः च पदद्वयं यदि समासं क्रियते, समासः क्रियते चेत् आदि अन्तः इट् बिकम्स् आद्यन्त, आद्यन्तः इति रूपं। यथा रामलक्ष्मण, रामश्च लक्ष्मणश्च डुवल् क्रियते चेत् रामलक्ष्मणौ, तथैव आद्यश्च अन्तश्च आद्यन्तौ इति डुवल्। अस्तु, टश्च कश्च टकौ, टकारः ककारः, टः च कः च इट् बिकम्स् टकौ। टकौ इतौ ययोः, टकारः ककारः इत् संज्ञकः यस्य अथवा ययोः वर्णयोः आगमयोः तौ टकितौ इति उच्यन्ते। एतावता स्पष्टं? That letter which has its संज्ञा, that tit takarah which has its संज्ञा, that kakarah which has its संज्ञा, तयोः यदि रूपं पश्यामः डुवल् चेत् टकितौ इति भवति। टकितौ। अस्तु, ततः अग्रिमम्। अधुना टित् आगमः आद्य अवयवः भवति। यस्य कृते विहितः तस्य आदि अवयवः भविष्यति, तस्य एव एकः पार्ट् भविष्यति। यदि कित् आगमः अस्ति चेत् सः अन्त अवयवः भविष्यति। यस्य कृते विहितः, जिसके लिए बताया गया है, उस पद का अंत्य भाग हो जाएगा, अंत्य अवयव हो जाएगा, उसका ही पार्ट कहा जाएगा। ठीक है। अभी ये यहाँ वस्तुतः इसकी जरूरत नहीं है। ठीक है। उदाहरणम् अहम् एकमेकं प्रत्येकस्य कृते वदामि। पश्यन्तु, टित् आगमः तस्य विषये एकम् उदाहरणमस्ति। उदाहरणं तु अग्रे अग्रे वर्तते, किन्तु मया अत्र पूर्वमेव आनीयते। इट् धातोः, इट् धातु वर्तते, इट् स्तुतौ इति। तस्य धातोः परस्य यदि द्वे प्रत्यये परे वर्तते चेत् द्वे प्रत्ययः यः अस्ति तस्य कृते इट् आगमः विधीयते। अधुना पश्यन्तु, इट् इति आगमः। इट् आगमः टित् अस्ति, कित् अस्ति, उत मित् अस्ति? इट् इत्यत्र यः इट् आगमः सः टित् अस्ति, कित् अस्ति, उत मित् अस्ति? सरलं खलु। टकारः अस्ति, टकारस्य इत् संज्ञा भविष्यति।
नाम टित् अस्ति। टित् अस्ति। अस्तु, अधुना परिस्थितिः एवं वर्तते। इट् इति धातु, तस्य अनन्तरं वर्तते द्वे प्रत्ययः। निमित्तमपि अस्माभिः प्राप्तं, स्थाने अपि अस्माभिः प्राप्तम्। अधुना यः द्वे इत्यस्य कृते इडागमः विहितः, सः इडागमः द्वे इत्यस्मात् प्राक् भवति उत परं भवति इति प्रश्नः। इति प्रश्नश्चेत् गतसूत्रेण किम् उक्तं, यदि आगमः टित् अस्ति चेत् सः पूर्वं कर्तव्यम्, यदि आगमः कित् अस्ति चेत् अन्ते कर्तव्यम्। अयं तु टित् अस्ति इति कृत्वा सः कुत्र भविष्यति, द्वे इत्यस्मात् प्राक् तस्य एव अवयवः भविष्यति। अधुना एवं तेन रूपं किं साध्यते, इति द्वे इति रूपं साध्यते। अवगतं, स्पष्टमस्ति खलु। यस्य कृते विहितः तस्य आदि अवयवः भवति यदि टित् वर्तते। अयम् इट् आगमः, तस्य टकारस्य इत् संज्ञा आसीत् इति कृत्वा सः टित् इति ज्ञायते। टकारस्य इत् संज्ञा आसीत्, तस्य इट् आगम में जो ट है उसकी इत् संज्ञा हो जाती हलन्त्यम सूत्र से। अभी इत् संज्ञा हो जाने के कारण उसको क्या कहा जाएगा, टित् कहा जाएगा। जिसके जिसके टकार की इत् संज्ञा, उसको टित् आगम कहा जाएगा। अभी ये टित् है, चलो, लेकिन करना कहाँ है, ऐसा प्रश्न आने पर हमने देखा आद्यन्तौ टकितौ। वो क्या बोलता है, जिस आगम की टित् संज्ञा है वो आगम हमेशा जिसके लिए बताया गया है उसके पहले भाग में करना चाहिए, आदि भाग में करना चाहिए, आदौ करना चाहिए। ठीक है, द्वे के लिए बताया था इड आगम, तो वो कहाँ हो जाएगा, पहले हो जाएगा। इतना ही, इसका एक एग्जाम्पल मैंने रखा। ये दोनों प्रश्न चिन्ह हैं, उत्तर क्या होगा, आदि होगा। कस्मात्, टित्वात्। यत्र यत्र टित्वं तत्र तत्र आदौ स्थापनीयः इति अर्थः। ठीक है, अग्रे सरामि। अधुना अन्यद् उदाहरणं ददामि। भी धातु वर्तते। भी धातोः यदि निच् प्रत्ययः परे वर्तते चेत् तत्र शुक् इति आगमः भवति। अधुना शुक् आगमे अयं टित् अस्ति, कित् अस्ति, उत मित् अस्ति इति ज्ञातव्यं प्रथमतया। शुक् इति आगमः। शुक् आगमे इत् संज्ञा कस्य अस्ति, क इत्यस्य इत् संज्ञा। वस्तुतः उकारस्यापि कित् संज्ञा, किन्तु ककारस्य अत्र स्वीकर्तव्यम्। कित् आगमः यत्र अस्ति, विहितः वर्तते, कस्य कृते विहितः, भी धातोः। षष्ठीपदेन सर्वदा स्थानि स्वीक्रियते खलु। अत्र षष्ठी वर्तते भी धातोः। निमित्तं किं, निच् प्रत्यये परे सति किं भवति, शुक् आगमः भवति चेत् अयम् आगमः भी धातोः कृते विहितः। अस्तु, किन्तु सः पूर्वं स्थापनीयम् उत अन्ते स्थापनीयम् इति प्रश्नः अधुना। इति प्रश्नश्चेत् सः आगमः तस्मिन् आगमे कस्य इत् संज्ञा अस्ति तद् द्रष्टव्यम्। अधुना अत्र ककारस्य इत् संज्ञा आसीत् इति कृत्वा अयम् आगमः कित् आगमः इति ज्ञायते। यदि आगमः कित् अस्ति चेत् किं कर्तव्यम्, अन्ते स्थापनीयम्। डबल वकारः अभूत्, टाइपो अस्ति, भवन्तः स्पष्टीभवेत्। अस्तु, अन्ते कर्तव्यः नाम किम्, इदं रूपं न क्रियते। अत्र भिष् इ, भिष् प्लस अत्र इकारस्य आवश्यकता नास्ति, निच् प्रत्ययस्य इकारः अस्ति इति ज्ञातव्यः तावदेव, उचितमेव। अत्र कलर् मया शकारः कलर् करणीयः आसीत्, मया इकारः कृतः, प्रमादः। अस्तु, अग्रे कित् आगमः अपि स्पष्टम्। अधुना मित् विषये किञ्चित् बोधयामि। अधुना मिदचोन्त्यात् परः सूत्रं किं वदति, यत्र यत्र मित् आगमः कर्तव्यः सः अन्त्यात् अचः कर्तव्यः। तत्र यदि बहवः अचः स्वराः वर्तन्ते चेत् अन्तिमः यः स्वरः तस्मात् परं मित् आगमः करणीयः।
उदाहरणं किम् एकम् अनलुः शब्दस्य सम्बुद्धिप्रत्यये परे सति अम् इति आगमः विधीयते। अनलुः इति कश्चन शब्दविशेषः, तस्य सम्बोधनं यदि परे वर्तते, सम्बोधनस्य प्रत्ययः सुप्रत्ययः यदि अग्रे आगच्छति, तदा अनलुः इति शब्दस्य अम् आगमः विधीयते। अस्तु, अधुना आगमः कः? अम्। तत्र इत् संज्ञकः कः वर्णः? मकारः इति चेत् तस्य का संज्ञा? मित् इति संज्ञा भवति। मित् संज्ञा कृता। अधुना मित् संज्ञायाः फलं किं? मिदचोन्त्यात् परः यः यः मित् आगमः भवति सः अन्त्यात् अचः करणीयः। चेत् अनलुः इत्यस्मिन् शब्दे कति अचः सन्ति? डकार उत्तर अकार, डकार उत्तर उकारः तृतीय, अच् त्रयं खलु। अधुना तृतीयः यः उकारः, तस्मात् अनन्तरं कः आगमः भविष्यति? अ। अवगतः? कुत्र स्थापनीयः? यत्र अन्ते अन्तिमः यः स्वरः वर्तते तस्मात् स्वरात् अनन्तरं स्थापनीयम्। तेन अत्र पश्यन्तु, अनडु इति रूपं जातं। ततः यः वस्तुतः अत्र अनडु हकारः तत्र अग्रे आसीत्, हकारात् अपि प्राक् सः आगच्छति। अन्त्यात् अचः परः तत्र अयम् अकारः भवति। उकार प्लस अकारः तत्र सन्धि प्रकरणम् अधीतमेव। किं भवति? का सन्धि? कः सन्धि प्रकारः? उकारस्य स्थाने वकारः भवति। केन? प्रथममेव सूत्रं सन्धि प्रकरणस्य, अच सन्धि प्रकरणस्य। हिकस्थाने न स्यादचि संहितायां विषये खलु। तत्र उकारस्य स्थाने वकारः। अनड्वः, हे अनड्वः इति रूपं। हे वृषभ इति तस्य अर्थः। अस्तु, हे बैल, है ना? ठीक है, इतना क्लियर है, सरल था। यदि टित आगम है तो अंत में करना चाहिए, सही है ना? नहीं, हम हाँ टित तो नहीं होगा ना। हाँ, यस, आदि होगा, कित अंत में होगा, और मित ये अंत्य स्वर के बाद होगा। ओके, सॉरी सॉरी। ओके, नाउ आदौ बोधयामि। अग्रिमं सूत्रं, वस्तुतः अधुना एप्लिकेशन् दृष्ट्या इदं सूत्रं दत्तं वर्तते। अद्यन्तौ टकितौ इति परिभाषासूत्रम् अस्माभिः पठितम्। आद्यन्तौ टकितौ किं वदति? यदि टित् अस्ति चेत् आदि आगमः भवति, यस्य कृते विहितः तस्य आदौ भवति। यदि कित् अस्ति चेत् यस्य कृते विहितः तस्य अन्ते भवति। अधुना पश्यन्तु, सूत्रार्थं पश्यन्तु, स्पष्टं भविष्यति। नोः कुक्टुक्षरी इति सूत्रं। सूत्रार्थः कः? वास्तः। वास्तः नाम किं? यदि ङ तथा न इत्यस्य कृते किमपि विधीयते, किं विधीयते? ङ इत्यस्य स्थाने कुक्, नः इत्यस्य स्थाने टुक् आगमः भवति। कुक् टुक् आगमः भवति। कदा? शर प्रत्यये परे सति, शरि प्रत्यये परे सति। किन्तु कीदृक्? वा भवति, वास्तः। अत्र नोः इति षष्ठी द्विवचनं स्थाने वर्तते खलु। आदेशरूपेण आगमरूपेण किं विधीयते? कुक् टुक् इति द्वयं खलु। कदा भवति? शरी प्रत्यये परे सति। शर प्रत्याहारे किं किम् आगच्छन्ति? एतावत् कालः, एतावन् श श स शशसर् इति खलु। यदि शकारः शकारः मूर्धन्यशकारः परे वर्तते चेत् ङ इत्यस्य स्थाने कुक्, न इत्यस्य स्थाने टुक् इति विधीयते। गणोः कुक्टुक्षरि, नोः कुक्टुक्षरि। किन्तु कथं? विकल्पेन। अधुना पश्यन्तु, उदाहरणमस्ति प्राङ्
षष्ठः प्राङ् षष्ठः तत्र प्राङ् इति एकः शब्दः तत्र ङ इति वर्णः भवति अधुना ङकारात् यदि कुत्रचित् ङ वर्तते तस्मात् अनन्तरं यदि शर प्रत्याहारस्थ कश्चन वर्णः आगच्छति चेत् आगमः विधीयते कुक् अधुना कुक् आगमः तैः विहितः अयं कुक् कीदृशः वर्तते तस्य ककारस्य इत् संज्ञा अस्ति इति कृत्वा तस्य किं नाम अधुना कित् इति नाम अयम् आगमः कीदृक् वर्तते कित् आगमः वर्तते अधुना यत्र यत्र कित् आगमः करणीयः सः आगमः आदौ भवति अन्ते भवति उत अन्त्यात् परः भवति कित् अस्ति चेत् अन्ते भवति कस्य यस्य कृते विहितः तस्य अन्ते भवति करेक्ट सो दिस कुक् आगम इज we should place it into here right prang here we can put kuk agamah why because it was explained to happen with nga इत्यस्य स्थाने कुक् इति आगमः नकारः यदि कुत्रचित् वर्तते अत्र आगमिष्यति उदाहरणं नकारस्य अपि तस्य कृते यदि किमपि विधीयते चेत् तत्र टुक् इति आगमः विधीयते अत्र प्रथमम् उदाहरणम् अस्ति ङ इत्यस्य कृते प्राङ् तस्य परे यदि शर प्रत्याहारस्थ कश्चन वर्णः भवति चेत् तत्र ङ इत्यस्मात् कुक् आगमः भवति अयं कुक् आगमः ककारस्य इत् संज्ञा आसीत् इति कृत्वा ङ इत्यस्मात् अन्ते भवति इत्यस्मात् परं भवति अधुना अत्र कुक् आगमः विधीयते प्राङ् क प्लस् षष्ठः ककार प्लस् शकारयोः संयुक्तवर्णाक्षरं जायते तेन प्राङ् षष्ठ इति सन्धिप्रकारः वस्तुसन्धिप्रकारेण संयुक्ताक्षरं भवति प्राङ् षष्ठ इति एकं रूपम् इदं रूपं पाणिनिना विधीयते किन्तु तत्र वार्तिककाराः पाणिनेः पूर्वम् अपि अभवन् ते वदन्ति न वार्तिककाराः वदन्ति चयोः द्वितीया शरीपरे सति पौष्करसादेः इति वाच्यं तत्र आचार्याः अभूवन् ते वदन्ति यत्र यत्र कुक् आगमः टुक् आगमः विधीयते तत्र वस्तुतः वर्णद्वितीयः कर्तव्यः तेन किं प्राङ् षष्ठः समान एव स्थितिः अत्र कुक् ये करने के अलावा वहाँ क्या कर दीजिएगा वर्ण वही कुक् आगम का दूसरा क वर्ग का दूसरा लेटर क्या है ख वो कर दीजिएगा तो वह दूसरा रूप आपको ऐसा भी दिखने को मिलेगा प्राङ् षष्ठः तो उन्होंने ये एक रूप दिया है जो पाणिनि मत में ऐसा होता है और दूसरा जो रूप दिया है वो पौष्कर सादि ऐसे कुछ आचार्य हो गए उनके मत में है और वा इति कथनेन किम् अयं कुक् आगमः अपि विकल्पेन भवति एकस्मिन् पक्षे भविष्यति तत्र एवं रूपं यस्मिन् पक्षे कुक् आगमः न भवति तत्र प्राङ् षष्ठः इति रूपम् ठीक है इतना स्पष्ट है हाँ एक क्वेश्चन है सर सो ये ऑप्शनल है क्या लास्ट जो आपने थर्ड दिया है दैट मींस नंबर 1 इज ऑप्शनल मतलब अयम् इदं वाह ओके वाह सॉरी आई डिडंट सी दैट सॉरी अस्तु अधुना अन्यद् उदाहरणम् अधुना अत्र स्थापयामि निमेषं ओके अत्र किञ्चित् परिवर्तनं करोमि क्रममध्ये
यथा पूर्वं स्थापितं तथैव स्थापयामि, तेन इतोपि स्पष्टता भविष्यति। अस्तु, अधुना द्वितीयम् उदाहरणमस्ति सुगन् प्लस् षष्ठः। सुगन् तत्र तथैव लिखामि, सुगन् प्लस् षष्ठः इति उदाहरणम्। अधुना सुगन् इत्यत्र नकारः वर्तते, नकारः वर्तते। सूत्रे किम् उच्यते? ङ इत्यस्य कृते कुक् आगमः भवति, नकारस्य स्थाने नकारस्य कृते टुक् इति आगमः भवति। अधुना अत्र तादृगेव स्थितिः वर्तते। पदस्य अन्ते नकारः अस्ति, नकारात् परे शरप्रत्याहारस्थ षकारः वर्तते। यदि तादृक् स्थितिः वर्तते चेत् नकारस्य कृते टुक् आगमः विधीयते। टुक् इत्यत्र पुनः ककारस्य इति संज्ञा अस्ति इति कृत्वा अयम् आगमः कीदृक् भवति? कित् आगमः भवति। ककारस्य इति संज्ञा अस्ति इति कृत्वा अस्य अपरं नाम भवति कित् आगमः। कुक् इति अपि कित् आगमः, टुक् इति अपि कित् आगमः। कस्मात्? तयोः मध्ये यः क वर्णः तस्य इति संज्ञा अस्ति। ठीक है, ओके। सः कुत्र भवति? यस्य कृते विहितः तस्य अन्ते भवति, आद्यन्तौ टकितौ इति सूत्रेण। आद्यन्तौ टकितौ सूत्र क्या बोलते हैं? यदि टित् आगम है तो आदि में होगा, यदि कित आगम है तो अंत में होगा। तो यहाँ क्या हो जाएगा? पाणिनि मत में इस सूत्र के अनुसार सुगण प्लस यहाँ टुक आगम वस्तुतः लिखना चाहिए, उसका अवशिष्ट टकार ही रहता है, इसलिए मैंने केवल ट लिखा। ठीक है, वैसे कुक आगम में केवल क अवशिष्ट रहता है यहाँ। ओके, कथम? ककारस्य हलन्त्यम् इत्यनेन इत् संज्ञा, उकारस्य उपदेशे अच अनुनासिक इत् इत्यनेन इत् संज्ञा वर्तते चेत् तत्र उकारः किमर्थं स्थापितः इति प्रश्नः। विदौट् स्वरस् वी कैन नॉट प्रोनाउंस टिक, that will sound very badly, so they put always some swara in between that, right? So उकारः किमर्थम्? उच्चारणार्थः इति वक्तव्यम्। तथैव अत्रापि टुक् इति ट उ क ककारस्य इत् संज्ञा अस्ति बाय हलन्त्यम्, उकारस्य इत् संज्ञा उपदेशे अच अनुनासिक इत्, तथा टकारः तावदेव अवशिष्यते। सुगणात् ट षष्ठः यदि एकत्र कुर्मः चेत् एवमेव रूपं भविष्यति। सुगणात् षष्ठः तत्र लघुसिद्धान्तकौमुदौ प्रदत्तमेव, भवन्तः द्रष्टुं शक्नुवन्ति। ततः वार्तिककाराः आगच्छन्ति, ते वदन्ति यदि भवन्तः टकारः आगमरूपेण कुर्वन्ति तस्य द्वितीयं वर्णं कुर्वन्तु इति तेषाम् अभिप्रायः। चेत् चयोः द्वितीया शरि पौष्करसादेः इति वाच्यम्। अस्तु चेत् तेषां मते पौष्करसादि इत्येषाम् आचार्याणां मते तत्र ठकारः वर्णद्वितीयः भवति चेत् तत्र पुनः यदि संयुक्ताक्षरं कुर्मः चेत् तत्र भवन्तः रूपं द्रष्टुं पारयिष्यन्ति लघुसिद्धान्तकौमुदौ। यत्र टुक् इत्यस्य अभावः वर्तते इति आगमस्य अभावः, तत्र तु सुगण् षष्ठः इति रूपं भवति, तावदेव अत्र विशिष्टः। अधुना प्रश्नः इत्यस्मिन् विषये सन्ति चेत् प्रष्टव्याः, नो चेत् अयम् आगमः इदम् आगमप्रकरणं वयम् अग्रे नेष्यामः। प्रश्नाः सन्ति न सन्ति? I have a question, sir. In the doubling one, where we are making ka and tha, so it is, if it is cook, then it will become second from ka and kha, and if it is ta tha tuk, if it is tuk, then it becomes ta. Is that right? Correct. Okay, thank you. Okay, so let's stop here and we will join another meeting to discuss. That means that groups first two letters, right? Second letter we have to put in.
according to Paushkarasadi Acharya. Whenever there is a Kukagama, he will say there we need to put second letter of that Kakara. So Ka Varga, Ka, Kha. Whenever there is a Tukagama, second letter of Ta Varga, Tha. That's it. Okay. Shanti Path we will. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om. Hari Om. Another link I am sending into group. Ending the meeting.